इदं नम इदं श्रीदक्षिणा। श्रीदक्षिणामूर्तये। ॐ स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधितविविधभूषं दक्षिणामूर्तिमीडे। ॐ नमः शिवाय गुरवे सच्चिदानन्दरूपिणे चित्प्रकाशाय शान्ताय परमार्थावभासिने। ह्यः नादबिन्दुमरुत्क्रमादित्यस्य पश्यन्ती दशायां नादबिन्दुमरुत्क्रमात् इत्यस्य विचारः कृतम् अस्माभिः। अस्य अग्रे द्वितीय तानि दृष्ट्वानुसृजति दृष्टा सृष्ट्वावानुपश्यति पश्यन्त्याः सत्यरूपायाः सत्यत्वे न दर्शनम्। असत्ये सत्यदृष्ट्यैव पश्यन्त्यां मलिनात्मनाम् असत्यान् सत्यरूपान् वा कथं सृजति कल्प्यताम्। एवं पश्यन्त्याः सत्यरूपत्वम् असत्यरूपत्वं वा विमृश्यते। आदौ सत्यरूपत्वं प्रत्याचष्टं, तदनन्तरम् असत्यरूपं प्रत्याचष्टं, तदनन्तरम् उभयोः सत्यासत्ययोः सन्धिर्नास्ति इति गतकारिकासु प्रोक्तम्। इदानीम् अग्रे तानि दृष्ट्वा अनुसृजति सृष्ट्वा वानुप्रविशति उपनिषत् सृष्टिप्रक्रियायां तत् सृष्ट्वा तदेव प्राविशत् इत्यस्य अनया रीत्या अस्य विवेचनं क्रियते। तानि दृष्ट्वा अनुसृजति सृष्ट्वा वा अनुप्रपश्यति। ये प्रपश्यति इत्यत्र पश्यन्ति पश्यन्ति इत्यस्य व्युत्पत्तिः पश्यन्ति इति पदस्य अर्थः सर्वत्र मीमांस्यते। पश्यन्ति पदं पश्यन्ति इति पदस्य मीमांसा वैयाकरणरीत्या कथं भवति? एकः अत्र एवं विचारणीयं प्रसङ्गः यत् अत्र पश्यन्त्या परिमिता ये सन्ति, ये पश्यन्ति परमं पदम् इति कथयन्ति शाब्दिकाः, नागेशभट्टादि इमे वैयाकरणाः, तन्मतं निराचष्यते। यतोहि पश्यन्ति परमं पदम् इति उक्ते सति पश्यन्त्याः परतरा परा नाम काचित् अवस्था नास्ति, सा च परा परमेश्वरा अविनाभूताः भवति, तस्याः एभ्यः स्वीकारः न क्रियते। परावस्थाया शक्तितत्त्वस्य न क्रियते। इमे केवलं शिवतत्त्वम् ईश्वरतत्त्वं वा जानन्ति, अतैव येषां जडत्वम् उक्तम्। यतोहि अग्रिमे तृतीये आहनिके शक्ति परायाः भगवत्याः शक्त्यात्मकत्वं मीमांस्यते। अतएव कश्चित् साम्प्रदायिकः विवादः नास्ति। विवादः तावदेव वर्तते यावत् पश्यन्ति एव त्रीणि एव मन्तव्या चत्वारि वा पदानि स्वीकर्तव्या इत्येव विवादः अस्ति। तेन यतोहि एकः षड्विंशतमो श्लोकः। विंशः, अच्छा। इति चेत् चिन्तयन्तां चेत् इति चेत् चर्च्यतां तावत् पश्यन्ति युज्यते यथा। वर्तमानसमारूढा क्रिया पश्यन्ति उदाहृता। सत्या सृजत्यसत्यानि वर्तमानसमारूढा क्रिया पश्यन्ति उदाहृता। वर्तमानकालारूढा दर्शनक्रिया हि वागात्मककर्तृनिष्ठा पश्यन्ति शब्दस्य अर्थः। शब्दस्य अर्थः दृशिश्च धातुः सकर्मकः, सकर्मकक्रिया इति दृश्यम् अत्र कर्म निरूपणीयं। सकर्मकधातुः कश्चित् कर्मं किं पश्यति इति यावत्तु ज्ञापनीयं। स्वरूपं विधानं च तस्याश्चर्चयितुम् आह वर्तमान इति। वर्तमानकालारूढा दर्शनक्रिया हि वागात्मककर्तृनिष्ठा पश्यन्ति शब्दार्थः। दृशिश्च धातुः तदेव पर्यालोचयन्नाह यद्याभासान् इति। यद्याभासान् घटपटादिरूपान् इदन्तया पश्यति तत्तेषां सत्यासत्याता विचारे सत्यता तावद् असत्यविभक्तान् अन्यरूपोपग्राही ग्राहितात्मकं विवर्तम् इच्छद्भिः दर्शनभ्रंशाय वाच्य। तत्पूर्वं ह्यस्तने अस्माभिः विचारितं दर्शनभीत्या ये विवर्तं, ये जनाः विवर्तम् इच्छन्ति तेषां दर्शनभीत्या ये परिणामम् इच्छन्ति तेषां असत्ये पुनर्दृश्ये नासत्यपदार्थदर्शित्वे पश्यन्त्याः सत्यता योगः। येषां मते पश्यन्त्याः सत्यता न सिद्ध्यति। ये परिणामवादेपि न सिद्ध्यति, विवर्तवादेपि न सिद्ध्यति। एवं सति अविद्यावादोऽपि न युक्तः। तत् ह्यस्तने अस्माभिः मीमांसितम्। इदानीं खड्विंश अज्ञातेषु न सृष्टिः स्याद् इष्टं क्रीडादिकं न च तानि दृष्ट्वा अनुसृजति सृष्ट्वा वा प्रपश्यति। न च क्रीडार्थं सृष्टिः इति अन्ये तत्र वर्तते गौडपादकारिकायां अन्ये विकल्पिताः। तत्र क्रीडार्थम् अपि सृष्टिः ज्ञातान् सृजत्यतौ असौ ज्ञात्वा नेति ज्ञातेष्वदर्शनम् अज्ञातेषु न सृष्टिः स्याद् इष्टं क्रीडादिकं न च। तत् अस्माकं यत् मतं वर्तते, अस्माकं मतं नास्ति, अन्येषाम् इति अन्ये क्रीडार्थं सृष्टिरित्यन्ये अन्ये क्रीडार्थं सृष्टिम् इच्छन्ति तेषां मतम् अत्र प्रत्याचष्टं क्रीडादिकं न च तानि दृष्ट्वा अनुसृजति सृष्ट्वा वानुप्रपश्यति पश्यन्त्याः सत्यरूपायात् तत् सत्यत्वे न दर्शनम्। तानि दृष्ट्वा तानि क्रीडार्थं सृष्टिनिमित्तं किमस्ति तत् पुरा यद् मीमांसितं तत् इदानीम् अनेन अस्वीकृतं सोमानन्देन। पश्यन्त्याः सत्यरूपायात् तत् सत्यत्वे न दर्शनम् असत्ये सत्यदृष्ट्यैव पश्यन्त्यां मलिनात्मता। यदि पश्यन्त्याः सत्यरूपा पश्यन्ती भवति तर्हि तत् सत्यत्वे दर्शनं न भविष्यति। यदि असत्या मन्यते तर्हि सत्यदृष्ट्या एव पश्यन्त्यां मलिनात्मता पश्यन्त्याः सम्यक् ग्रहणं न भविष्यति, मलिनं ग्रहणं भविष्यति, यथार्थं ग्रहणं न भविष्यति। इदानीं तर्हि कथं भवति सत्यत्वे दर्शनं न भवति इति कथं? यदि स्वयं सत्यः तर्हि व्यतिरिक्तान् पदार्थान् गृह्णाति, प्रकाशयति, दर्शयति। यदि स्वयं सत्या तर्हि सत्यव्यतिरिक्तान् अन्यसत्यान् पदार्थान् ग्रहीतुं नार्हति। अच्छा अच्छा, तद्भिन्नसत्ता। किन्तु अत्र तु अस्मिन् मते तु तद्भिन्नपदार्थानां सत्यत्वम् अस्ति इत्येव स्वीक्रियते खलु। भिन्नपदार्थानां सत्यत्वम् आदौ अभिन्नपदार्थः अत्र पश्यन्ति पदस्य अस्य कर्मकत्वे धातुः सकर्मकः धातुः वर्तते। किं पश्यति इति वीप्सायां सत्यान् पदार्थान् पश्यति, असत्यान् वा पश्यति, और एवं मीमांस्यते। पश्यन्त्याः सत्यरूपाया तत्सत्यत्वे न दर्शनं। यदि पश्यन्ति स्वयं सत्यरूपा तर्हि सत्यत्वे सत्यस्य अन्य सत्यत्वे सत्यभिन्नत्वं स्वयं स्वात्मानम् एव अवलोकयिष्यति। सत्यद्वयं सत्यत्वे अन्य सत्यत्वं अन्यदर्शनं न भविष्यति, दृश्यं न भविष्यति, सत्यान्तरं न स्पष्टम्। सत्यसर्गदर्शने प्रागुक्ते अविद्या पर्यालोचना प्रसंगदानाय पुनर्विकल्पिते प्रयोजनं विनैव अविद्याकृतं सर्गः इति पर्यालोचयन्नाः। अविद्यास्या इति। अविद्या किं पश्यन्त्याः स्वधर्मः परधर्मः वा? स्वधर्मत्वे तस्याः अविद्या स्वभावत्वे मालिन्यं स्यात्, परधर्मत्वे वा कस्य परस्य असौ धर्मः? न हि अद्वयवादे ब्रह्मणः कश्चित् अर्थः परो अस्ति इति शास्त्रे विषयः। अच्छा, इदानीं ब्रह्मवादी दृष्ट्या इदानीं ब्रह्मदृष्ट्या सत्यते ये तु प्रपञ्च ये विवर्तवादः तु निराकृतं। विवर्तवादे दृश्यभ्रंशः भवति, परिणामवादेपि असत्यत्वं भवति, और अत्र असत्ये सत्यदृष्ट्या एव पश्यन्त्यां मलिनात्मता, मलिनात्मतां नाम अविद्यादिसंसर्गः प्रसज्यते। असत्यान् सत्यरूपान् वा कथं सृजति कल्प्यताम्। तो ये पश्यन्ति दशायाम् असत्यरूपान् सत्यरूपान् वा भावान् पश्यन्ति कथं सृजति इति कल्प्यताम्। अर्थात् ये अत्र किञ्चित् क्षोधक्षमः प्रसङ्गः। स्वातन्त्र्यात् कर्तुम् अकर्तुम् अन्यथा कर्तुं स्वातन्त्र्यम् इति स्यात् चेत्, यदि धर्मः नास्ति, द्वये ब्रह्मव्यतिरिक्तम् अन्यपदार्थस्य सत्ता नास्ति, कस्यचित् धर्मः नास्ति, केवलम् ईश्वरस्य स्वातन्त्र्यं यत् उक्तं कारिकासु देवस्यैष स्वभावोऽयम् आप्तकामस्य का स्पृहा। देवस्य स्वभाव एव स्वातन्त्र्यशक्त्या एव ईश्वरः एवं सत्य तत् पदार्थान् निर्माय तान् प्रकाशयति, पश्यन्ति क्रियायाः कर्म भवति इति चेत् तस्य उच्छेदः न शक्यते। यदि स्वतन्त्रतायाः निवारणं स्वातन्त्र्यात् दुर्निवार्यैव स्वतन्त्रः केन वार्यते तत्त्वान्यत्वैरवाच्या वा यद्यविद्या विधीयते। तन्निवृत्तिकारणाभाव प्रमुख प्रेक्षिप्रवृत्तिकत्वेन स्वातन्त्र्यापत्तेः। न स्पष्टं? स्पष्टं। मालिन्यम् अविद्यायोगः परधर्मे स्वधर्मे परधर्मे आस्तां तावत् स्वधर्म परधर्मस्य मीमांसा अत्र न क्रियते। यदि स्वतन्त्रा एव स्यात् परस्य शास्त्रानिष्ठस्य तत्र यदि अद्वैवादे ब्रह्मणः कश्चित् अर्थः परो अस्ति इति शास्त्रे अभीष्टः, तो तस्य स्वतन्त्र ईश्वरस्य स्वातन्त्र्यं तत्र हेतुः इति चेत् स्वातन्त्र्यात् दुर्निवारैव स्वतन्त्रः केन वार्यते, स्वतन्त्रः केनचित् वारयितुं कस्यचित् बाध्यता न भवति, स्वतन्त्रः यः स्वतन्त्रः। अत एव पश्यन्त्या स्वातन्त्र्यात् स्वतन्त्रः केन वार्यते तत्त्वान्यत्वैरवाच्या वा यद्यविद्या विधीयते। यदि तत्त्वान्यथा तत्त्वान्यत्व नित्यत्वादिभिर्वस्तु धर्मैर्वाच्यानि अवस्तु पुनरविद्या निस्वभावा कथं स्वभावात् स्वभाववत्ता व्यपदेशार्हः स्याद् इति चेत् तदवस्तुभूता सा पश्यन्त्या दृष्टा न वा। यदि न दृष्टा, ये अवस्तुभूता विद्याया कार्यभूतानि वस्तूनि सन्ति तान् अविद्या वस्तुतः लक्षयति, अविद्या तान् तेषां प्रतीतिर्भवति, पश्यन्त्या दृश्यन्ते न वा दृश्यन्ते इत्यत्र अग्रिम 21तमे श्लोके मीमांस्यते। यदि दृश्यते, यदि न दृश्यते स्वातन्त्र्येण, यदि स्वातन्त्र्यम् इत्यपि चेत् स्वातन्त्र्येण यत् पश्यन्त्याः अवलोक्यते उपलभ्यते ते भावाः पश्यन्त्याः अवलोक्यन्ते न वा लक्ष्यन्ते न वा। यदि लक्ष्यन्ते तर्हि, यदि न लक्ष्यन्ते तर्हि पश्यन्त्यां जडत्वम् आपद्यते, यदि लक्ष्यते तर्हि दृश्यत्वम् आपद्यते। एवं कृत्वा पश्यन्ति जाड्यमायाति सर्वदर्शनाभावाद् अपश्यन्ति स्यादित्यर्थः। अथ तया दृष्टा तद् दृष्ट्वैवोपलक्ष्यते इव अपरविवेकेन प्रतिभातत्वात् तदनुसारितया वाच्यापि भवेत् इति यावत् तत्त्वान्यत्वैरिति बहुवचनं शौण्डार्धर्चादि न्यायेन। शौण्डार्धर्चान्यायः किं भवति सप्तमी षौण्डे। हा, सप्तमी महाभागाः सन्ति। रामसराय् महोदय किञ्चित् सप्तमी षौण्डिः, यत्र सप्तमी लक्ष्यते तर्हि लक्ष्यते षौण्डार्ध अर्धर्चादिन्यायः। न्यायः सप्तमी षौण्डैः अर्धचाः पुंसि च इति पाणिनीये यथा बहुत्वेन आश्रयगतं बहुत्वं लक्ष्यते यथा षौण्डादयः इति च कः भावः इति ज्ञातव्यम्। अवाच्यत्वेन महोदय किञ्चित् उच्यते वा? नहि आगता। मैक् म्यूट् आफ् कर्तव्यम्। स्क्रीन के ऊपर आप टच करेंगे ना, उसमें माइक है रामसलाई जी, वो कटा हुआ लगेगा, देखिए। षौण्डार्धर्चादिन्यायः षौण्डार्धर्चादिन्यायः तत्त्वान्यत्वैरिति बहुवचनं तत्त्वान्यैः सर्वदर्शनाभावाद् अपश्यन्ति स्याद् इत्यर्थः। अथ तया दृष्टा तत् दृष्ट्वैव उपलक्षितैव अपरविवेकेन प्रतिभातवान् तदनुसारितया वाच्यापि भवेत् इति यावत्। तत्त्वान्यत्वैरिति बहुवचनं षौण्डार्धर्चादिन्यायेन। अत्र न्यायस्य बहुवचनं अवस्तुरूपत्वात् ये प्रसङ्गः भवति तत्त्वान्यत्वै पश्यन्ति यदि सर्वदर्शनाभावात् अपश्यन्ति स्यात् इत्यर्थः। अथ तया दृष्टा तद् दृष्ट्वैव उपलक्षितैव अपरविवेकेन प्रतिभातवान् तदनुसारितया वाच्यापि भवेत् इति यावत्। तत्र तत्त्वान्यत्वैरिति बहुवचनं तत्त्वान्यत्वैरिति बहुवचनं षौण्डार्धर्चादिन्यायेन इति वृत्तिकारः कथयति। यथा षौण्डादय अर्चादय इति तो जाड्यं स्वभावप्रच्युतत्वात् अत्र बहुवचनं मीमांस्यते। बहुवचनं किमर्थं कथम् आगतः? तो षौण्डार्धर्चान्यायेन बहुवचनं भवति। अवाचकत्वेन भवतां तस्याः रूपं कुतो गतम् अलक्षितस्वरूपाय अविद्यात्वं कथं स्थितं भेदबुद्धि अनुमानात् चेत् तर्हि लक्षिता तर्हि लक्षिता न चानुमानम् इष्टं तेऽपि अवस्थेत्यादि दूषणात्। अत्र भेदबुद्धि अनुमानात् चेत् यदि लक्षिता तर्हि लक्षिता, यदि अनुमानम् इष्टं नास्ति अनुमिता, लक्षिता नाम अनुमिता। अत्र अवाच्यत्वेन भवतां तस्या रूपं कुतो गतम् इति। हा, तस्या अवाच्यत्वेन भवता यदि अलक्षित तत्त्वे सति अवाच्यत्वे अव्यवहार्यत्वं भविष्यति। यतोहि ध्वनिः आगच्छति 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 सतीश जी, हाँ हाँ आगच्छति, ध्वनि आगच्छति, आवाज आ रही है, बोलिए। आ रही है, बोलिए। आश्रयगतः आगतः आश्रयगतं बहुत्वम्, आश्रयगतं बहुत्वम् अपेक्ष्य बहुवचनं तत्त्वज्ञात्वाभ्यां नित्यत्वा नित्यत्व व्यापकत्वा व्यापकत्व परिग्रह इत्यर्थः। अवाच्या अवस्तुरूपत्वात् जाड्यमायाति स्वभावप्रच्युतत्वात्। अत्र बहुवचनम् आश्रयगतं बहुत्वम् अपेक्ष्य एक एव आश्रयः, आश्रयस्तु एक एव, तत्र बहूनां भावानां ग्रहणं अर्धर्चा षौण्डादय अर्धर्चादय न्यायः। अलक्षित अवाच्यत्वेन भवतां तस्या रूपं कुतो गतम् अलक्षितस्वरूपाया अविद्यात्वं कथं स्थितम्? भेदबुद्ध्यनुमानात् चेत् लक्षिता तर्हि लक्षिता, न चानुमानमिष्टं ते व्यवस्थेत्यादि दूषणम्। लक्षिता अनुमिता, अनुमिता लक्षिता इत्यस्य अनुमिता। यदि अलक्षितस्वरूपा, यदि भेदबुद्धि अनुमानात्, यदि भेदबुद्ध्या अस्य भेदबुद्धिलक्षणेन अस्य अनुमानं भवति तर्हि तत् अनुमानमात्रं, तत्र अनुमानम् इष्टं नास्ति। तेपि अवस्थे इत्यादि दूषणात् अनुमानम् अत्र अनुमानविषयः नास्ति। कथं नास्ति? यत् अवस्था इत्यादि अनवस्था वा अवस्था इत्यादि अत्र व्याख्याने वर्तते। अवस्था देशकालानां भेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन प्रसिद्धिः अतिदुर्लभा। अतिदुर्लभा अत्र अवस्थादि दोषेण अनुमानम् अपि अत्र अनुमानप्रमाणं न स्वीकार्यम्। हस्तस्पर्शादिबान्धेन विषमे पथि धावता अनुमानप्रधानेन विनिपातो न दुर्लभः। न दुर्लभः, दुर्लभः नाम भवति विनिपातः अवश्यं भावी। यः अन्धः हस्तस्पर्शादिबान्धेन विषमे पथि धावत अवस्था देशकालाभ्यां भेदभिन्नासु शक्तिषु भावनाम् अनुमानेन प्रसिद्धिः अतिदुर्लभा। वाक्यपदीय देशकालानाम् अवस्था भेदभिन्नासु शक्तिषु भावानाम् अनुमानेन प्रसिद्धिरतिदुर्लभा। अनुमानेन अस्य प्रसिद्धिः न शक्यते, न सुलभा, अर्थात् नैव भवति। भवति वा रामसलाई महाभाग? ये प्रसिद्ध अनुमान भावानाम् अनुमानेन प्रसिद्धिः एक पदार्थः तेषाम् अनुमानेन सिद्धिः न भवति, कदाचित् पाकस्य कदाचित् सः पदार्थः अन्यदृशः प्रतीयते, कदाचित् सः पदार्थः अन्यादिक् प्रतीयते। अतः एक रूपेण पदार्थानां स्थितिः न भवति। अतः किञ्च एकम् अत्र तर्कः दत्तः टीकायां यत् शङ्खस्य शुचित्वं शास्त्रबलादेव मधुनः ग्राह्यत्वं वमनस्यापि वमितस्यापि मधुनः ग्राह्यत्वं शास्त्रबलादेव। अतः पदार्थानां ग्राहि विषये शास्त्रमेव प्रमाणम्, अनुमानस्य प्रामाण्यं भवितुं नार्हति। पदार्थ भावानाम् एकरूपता भावात् एवम् अवस्थादेशकालानाम् इति यावत् तु जातं। सत्या वा स्यादसत्या वा न मध्यायाः समन्वयाः मध्यमायाः। अच्छा, अत्र अग्रिमा कारिकापि अत्र उल्लिखति हस्तस्पर्शेन विषमे पथि धावता अनुमानप्रधानेन विनिमातो न दुर्लभः। यदि दुराग्रहः कश्चित् अनुमानं प्रमाणं कुर्यात् तस्य विनिपातः दुर्लभः नास्ति। सत्या सति सत्ये साधुः सति वा स्याद विद्या असत्या तद्विपरीता वा इत्यर्थः। कुतो विद्या न भवति इत्येवं तत्तुल्या काचिदापतेत्। ये विद्या न भवति इत्येवं कश्चित् तत्तुल्यां सत्या वा स्यात् असत्या वा न मध्यायाः समन्वयः। विद्या न भवति इत्येवं अविद्या असत्या काचिदापतेत् कश्चिदापतेत्। मध्यायाः संभवः सदसतो परस्पराभावरूपत्वात् न तृतीयराशि संभवो। तथा हि इयम् अविद्या विद्या न भवति इत्येवं विद्या पर्युदासेन समस्तविश्वात्मतया प्रथमाना न प्रतिषेधमात्ररूपा। अतश्च विद्या सदृशी काचित् विश्वात्मिका स्यात् अविद्या सत्यैव। अतश्च न निर्वाच्यं नापि अद्वयं विद्यानां सम्यग्ज्ञानानाम् अभावः प्रसज्य प्रतिषेधोऽपि यदविद्या तत्सा शून्यता निवृत्तिमात्रं न किञ्चिदिति यावत्। अतश्च शून्यायाः निरूपयाः पश्यन्ति नाम सम्यग्ज्ञानात्मकं पक्षो बाध्यता। सम्यग्दर्शनबाधेन द्वैतभ्रान्तिः अकिञ्चिद्रूपस्य बाधनशक्त्यभावात् नैष। न्यायेन शब्दनात्मिका परमेश्वरशक्तिरुच्यते। भवद्भिः ईश्वरोपगमप्रसङ्गात् अपि तु सूक्ष्मो वाच्याभेदेन स्थितो वाच्यः शब्दः इत्येवं शब्दात्मा असौ। पश्यन्ति च न ईश्वरप्रतिविज्ञायां शब्दनात्मिका परमेश्वरशक्तिः न भवति। अपि तु सूक्ष्मो वाच्याभेदेन स्थितो वाचकः शब्दः इत्येवं शब्दात्मा असौ। असौ नाम पश्यन्ति वाच्यवाचक सूक्ष्म वाच्याभेदेन स्थितो वाचकः। सतीश जी ध्वनिर्नागच्छति। सतीश जी हाँ जी, हाँ जी, धुन मैं सुनिए, आप अपना मैं म्यूट कर अभी आएगा आपके उसमें ना थोड़ा आवाज ज्यादा आएगा। अभी आएगा, ध्वनि आएगा, आवाज आएगी अभी। आप म्यूट करके आपका सुनाई दे रहा है, आपकी आवाज आ रही है, मैं अब आपका म्यूट कर रहा हूँ, तब स्वामी जी का आएगा अच्छे से। थोड़ा डिस्टर्बेंस है उसमें। जी स्वामी जी। तो अत्र ईश्वरप्रतिविज्ञा रीत्या अपि पश्यन्ति शब्दनात्मिका परमेश्वर शक्तिः न भवति। सिन्धु शब्दादि शब्दः भवति नादः, तत् ईश्वरप्रतिविज्ञायाम् एवम् उक्तम्। अन्यत्र आगमादिषु तु स्वीक्रियते शब्दनात्मिका ध्वनिः, किन्तु ईश्वरप्रतिविज्ञायां पश्यन्ति परमेश्वरशक्तिर्भवति, शब्दात्मिका शब्दनात्मिका परमेश्वरशक्तिः न भवति। तत्र किं भवति? पाण्यादेशे धराद्यात्मा वाचो वायव्यात्मना वायुआत्मता न किं सिन्धुशब्दादिवत् शब्दो न पश्यन्त्यादिके भवेत्। ईश्वरप्रतिविज्ञायां शैवदार्शनिकाः एवं स्थापयन्ति, एवं ज्ञापयन्ति यत् ईश्वर उपगमप्रसङ्गात् अपि तु सूक्ष्मो वाच्याभेदन स्थितो वाचकः शब्द एव शब्दात्मा एव पश्यन्ति भवति। वाचकत्वेन वाच्यवाचकयोः किञ्चित् अभेदात्मिका ईश्वदिवसे योगशास्त्रे तु पश्यन्त्याम् ईषत् शब्दार्थयो वाच्यवाचकयोर् ईषद् द्विदलनं प्रस्फुटनम् एव भवति। अत्र पश्यन्ति इत्यस्य इन्द्रियत्वाभावेऽपि पाण्यादि यथा पार्थिवत्वात् न परमार्थाः तथा वायवीवागपि पाण्यादिरिव। येषां मतं सोमानन्दस्य मतं यत् करपादादिवत् पश्यन्त्याः अपि वागात्मकत्वम् एव, वाग् एव भवति, किमपि वाग् एव न शब्दमात्रं पश्यन्ति मध्यमादौ स्थातुम् उत्सहते समुद्रघोषादेव तथा तत्रादर्शनात्। इन्द्रियत्वाभावेऽपि यदि इन्द्रियत्वं न भवति पाण्यादि यथा पार्थिवत्वात् न परमार्थः तथा वायवी वाग् अपीत्याह पाण्यादेव। इत्र वायवी वाग् इति येषां कश्चित् साम्प्रदायिकः प्रवादः भवति। अन्ये वाणी तु वागात्मिका वज्ञात्मिका भवति, अग्न्यात्मिका। किन्तु इदानीम् अनेन किम् आयातं समुद्रघोषादिरिव इत्यत्र समुद्रघोषः यथा समुद्रघोषः सिन्धुशब्दादिवत् शब्दो न पश्यन्त्यादिके भवेत्। ये ईश्वरस्थिता शब्दादिवत् पश्यन्त्यां शब्दः न भवति। एभ्यः ईश्वरप्रतिविज्ञाकारेण शब्दः इति पश्यन्त्याः शब्दात्मिका न स्वीकृतम्, अपि तु वाच्यवाचकयोः सूक्ष्मा वाग् वाच्याभेदेन वाचकः शब्द एव स्थितः, अतएव शब्दात्मा सिन्धुशब्दादिवत् तस्य अत्र पश्यन्त्यां न स्वीकृतम्। नरेश कुमार वहित्वा महाभागः किं नाद एव नास्ति तात्पर्यं? नाद एव नास्ति इति तात्पर्यं सिन्धुशब्दस्य नास्ति तात्पर्यं। नादः अत्र शब्द सिन्धुशब्दादिवत् शब्दः न भवति। नादात्मकत्वं तु आपतति एव, पुरा प्रोक्तम् अनेन नादबिन्दु मरुत्क्रमात् तस्य किं विस्तरः भवति। नादः तु अस्ति एव, किन्तु शब्दः न भवति। शब्द ईश्वरे तत्र काचित् अस्य ईश्वरत्वे ईश्वरप्रति शब्दनात्मिका परमेश्वरशक्तिः पश्यन्ती न भवति इति अत्र उक्तम्। न शब्दमात्रं पश्यन्ती मध्यमादौ स्थातुम् उत्सहते समुद्रघोषादिदेव तत्र तथा तत्र अदर्शनात्। न पश्यन्त्याः सत्यभूतायाः अविद्याया वादनम्। अजि समुद्रघोषादिवत् स्पष्टं जातं? न जातं। न पश्यन्त्याः सत्यभूताया अविद्यया बाधनम् अपि तु मध्यमाया इत्याह अथ इति। मध्यमाख्यया वाचा बाह्यत्वेन भेदेन आभास्य भेदेनाभास्यमानाभावाः अविद्यावशात् ग्राह्यात्। तत्रापि मध्यमा कस्य कार्यं पश्यन्ति अवस्थया सा जन्या हेतुना केन शबलां जनयेदसौ। ये पश्यन्ति मध्यमा कस्य कार्यं भवति और अस्मिन् अविद्याया संयोगः कथं भवति इति पृच्छति वादी। न हि तस्याः निमित्तं वा कारणं समवायी वा निमित्तत्वे पृथक्त्वं स्यात् समवाये तदात्मता। तस्याः मध्यमायाः कश्चित् निमित्तं न भवति, कश्चित् कारणम् अपि न भवति, समवायी वा कश्चित् तस्मिन् समवायसम्बन्धः अपि पश्यन्त्या न भवति। निमित्तत्वे यदि निमित्तं स्यात् तर्हि पृथक्त्वं पश्यन्त्याः पार्थक्यं स्यात्, समवायी तादात्म्यं स्यात् तर्हि मध्यमा पृथक् कश्चित् कल्पना एव अनर्थका न कल्पितव्या। तथापि अविद्यया योगः पश्यन्ति आत्मानमेव चेत् अन्नमूकं जगद्बाह्ये सर्वमेव भविष्यति। यदि अविद्याया योगः पश्यन्त्यात्मानमेव चेत् तो जगत् बाह्ये जगते सर्वं जगदान्ध्यं भविष्यति। जगदान्ध्यं कथं भविष्यति यदि उभौ पश्यन्ति मध्यमा पश्यन्ति इत्यनयोः अविद्या संयोगः मन्यते, पश्यन्त्याम् अविद्याया संयोगः मन्यते तर्हि तु पश्यन्ति शुद्धा नावशिष्यति। और यदि पश्यन्ति शुद्धा नास्ति, अविद्या न सम्पृक्ता पश्यन्ति तो तर्हि जगति अन्धत्वं मूकत्वं भविष्यति। यतो हि शुद्धाः पश्यन्ति स्वयं स्वात्मानम् एव स्वयं स्वसंविदाकारतया अवस्थास्यति। यतो हि अविद्याया योगः भवति तर्हि एव पश्यन्ति अन्यान् पदार्थान् ग्राहयति। तो एवं कृत्वा अविद्या शबल पदार्थानां ज्ञानं वा दर्शनं भवति। और ये अविद्याया संयोगे असति प्रतीति पदार्थानां दर्शनं न भविष्यति और अविद्याया संयोगे असति जगदान्ध्यं भविष्यति। जगदान्ध्यं नाम पश्यन्ति व्यतिरिक्तं कस्य ज्ञाप्य ज्ञेयत्वं ज्ञातृत्वं वा न भविष्यति। ज्ञातृत्व ज्ञेयत्वाभावे किमपि दर्शनादिक्रियायाः क्रिया एव लोपमेष्यति। तो तेन उक्तं जगदान्ध्यम् अन्धमूकवत् जड भविष्यति। अन्ध नाम किं दर्शनं भविष्यति, दर्शनं न भविष्यति। मूकत्वं नाम वाग्व्यापारः न भविष्यति। तो एवं कृत्वा पश्यन्ति मध्यमा इत्यनयोः सर्वविधं सम्बन्धः एकैकं कृत्वा निराचष्टम्। तो अविद्याया संयोगः येषां मतेपि प्रतिदेहं पृथक् किं स्यात् सर्वत्रैक्येन वासिता नानात्वं पृथक्त्वेन तदैक्यात् समशब्दता। अपरा अनेन एकः शङ्का उत्थाप्यते। पश्यन्ति वाग् प्रतिशरीरे इन्द्रियादिर्मनोवृत्तिः सर्वस्या एव लोपिता। पश्यन्ति किं शरीरे अन्तर्बहिर्सर्वत्र वा स्थिता। पश्यन्ति केवलं शरीरे अभ्यन्तरे वा और बहिर्वा स्थिताः। अन्तर्व्यापिता तस्या बाह्ये किं मध्यमादिना प्रसरेत नादबिन्द्वादि सापेक्षा चेत् अनीश्वरी। भवान् श्रोतुं शक्नोति किम्? एवं श्रीचरणः श्रूयते इदानीं। तो पश्यन्ति मध्यमा पश्यन्ति इत्यनयोः समवायाः कीदृशोऽपि सम्बन्धः न स्वीकृतम् अनेन। इदानीं पश्यन्ति प्रतिदेहम् अविद्याया संयोगः एवं मीमांसा, यदि अविद्यया संयुक्ता पश्यन्ति दशायां यदि अविद्याया संयोगः भवति तर्हि तत्र शुद्धत्वं न भविष्यति। पश्यन्ति यदि संयोगः नास्ति तर्हि शुद्धं भविष्यति। शुद्धः पश्यन्ति विषयान्, तस्य कश्चित् दर्शनक्रियायाः कर्म इति न सिद्ध्यति। समवायि तथा च पश्यन्त्या शुद्धता हानि, यदि पश्यन्त्या शुद्धत्वमेव तर्हि तेनापि प्रकारेण दोषमाह भविष्यति। भवनमताश्रयणे प्रत्यक्षबाधाम् अस्यार्थम् आह, ये जगदन्धं मूकवत् जगद् भविष्यति, कथं भविष्यति इति तदेवं पश्यन्ति मध्यमो उभय मुख्यगौणाभावेन सम्बन्धो योग्यः। यदि चैक्ये पश्यन्ति महात्म्यम् एव स्फुरति तर्हि अविद्याकालविषये वेदप्रथायामपि सर्वत्र तज्ज्योतिर्भावात् कथं व्यवहारोपपत्तिः। इदानीं पश्यन्ति प्रतिदेहं पृथग् वर्तते, पृथक् किं सा सर्वत्रैक्येन वा स्थिता, नानात्वं तत् पृथक्त्वेन तदैक्यात् समशब्दता। यदि प्रतिदेहे प्राणिदेहे पश्यन्ति पृथक् पृथक् वर्तते तर्हि सर्वत्र ऐक्येन वा स्थिता, तो नानात्वं यदि पृथक् वर्तते पृथक् पृथक् तो प्रतिदेहे प्रतीतिः पश्यन्त्याः पृथक् पृथक् प्रतीतिः भविष्यति। और यदि नानात्वं भवति, यदि तत् पृथक्त्वेन नानात्वं भविष्यति और ऐक्येन ऐक्यात् समशब्दता, समशब्दता नाम यथा कदाचित् मम हृदये अन्तःकरणे यत् स्फुरति तद् अन्येषाम् स्फुरति, तत्तु तारतम्ये आसक्त्या भवति, सन्निकर्षात् भवति। किन्तु एकस्मिन् अन्तःकरणे यत् शब्दादि व्यवहारः न भवति तस्य सर्वत्र प्राणिजातानां यत्र क्वापि पश्यन्ति वर्तते तत्र सर्वस्य तस्यैव शब्दस्य स्फुरणा भवितव्या। एवं पश्यन्ति शरीरात् बहिर्वा अभ्यन्तरे वा इति मीमांस्यते। तो अत्र अविभागः वैयाकरणमते अविभागात् पश्यन्ति सर्वथा संगृतक्रमा स्वरूप ज्योतिरेवान्तः सूक्ष्मा वा अनपायिनी, ये वैयाकरणमतं प्रस्तुतम्। शरीरैः प्रविभागश्चेत् तानि असत्यानि ते स्थितिः अविभागे इत्यादिकेन लक्षणेन सुलक्षिता। शरीरे अविभागात् पश्यन्ति, यदि अविभागा पश्यन्ति यानि अविभागा सा कथं सा स्यात्, ये वैयाकरणमतं हरिमतं ये अविभागात् पश्यन्ति सर्वथा संगतक्रम स्वरूप ज्योतिरेवान्तः सूक्ष्मावाक् अनपायिनी। एवं पश्यन्ति मध्यमायास्तत्कार्यं पश्यन्ति दशा भर्तृहरिणा एवं परिभाषिता। तो अस्मिन् दूषणम् अस्य दूषणं क्रियते। शरीरैः प्रविभागश्चेत् तानि असत्त्वानि ते स्थितिः असत्यानि ते स्थितिः अविभाग इत्यादिकेन लक्षणेन सुलक्षिता। अविभाग इत्यादिना यत् लक्षिता तत् लक्षणमेतत् लक्षणम् अतिशोभनम् इत्युपहासः। अव्याप्ति व्याप्तिपरिहारेण यत् विभागः इति उक्ता तत् लक्षणम् एतद् विलक्षणम् अतिशोभनम् इत्युपहासः। यतो लक्षणम् एव नास्ति। अविभागात् पश्यन्ति, अत्र अविभागाः नाम अविभागत्वम् अविभागाः कश्चित् लक्षणं नास्ति। अत्र सोमानन्देन वृत्तिकारेण उत्पलाचार्येण अस्य किञ्चित् उपहासः कृतं। लक्षिता सा लक्षिता एतद् विलक्षणम् ते अविभागात् पश्यन्ति पश्यन्त्याः अविभागत्वं कश्चित् लक्षणं वर्तते यद्वा केवलं ये आख्यातमात्रम्। लक्षणेन सृष्टिव्याप्ति व्याप्तिपरिहारेण लक्षिता यदि उच्येत तत्र लक्षणम् इत्येतद् विलक्षणम् अतिशोभनम् इत्युपहासः। यतो विलक्षणं लक्षणस्य यत् लक्षणं तद्विगमात् तदाह अविभागाति। अत एव पश्यन्ति असौ विभक्तदृश्यार्थोन्मुखी स्मृता तथा कथमविभागः स्यात् यतो हि लक्ष्यलक्षणपदयोर् अन्योन्यविरहः। यदि अस्मिन् अविभागात् पश्यन्ति इति वाक्ये अनेन दूषणं उक्तं यत् लक्ष्यलक्षणपदयोर् अन्योन्यविरहः भवति। यत एव पश्यन्ति असौ विभक्तदृश्यार्थोन्मुखी स्मृता, दृश्ये अर्थे औन्मुख्यं भवति लक्षणायाः, विभक्तदृश्योन्मुखी स्मृता। अतैव ततः कथं विभागः स्यात् यतो लक्ष्यलक्षणपदयोर् अन्योन्यविरहः। यतो लक्ष्यलक्षणयोर्पदयोः विरहः भवति, पार्थक्यं भवति। यतो विलक्षणं लक्षणस्य यल्लक्षणं तद् विगमात्, लक्षणस्य यत् विलक्षणं लक्षणं तत् अपास्तम्। अतैव भवन्मते यत् अविभागः प्रोक्तम्, अविभागः तु पश्यन्ति, अविभागः कथं स्यात् यतः पश्यन्त्यसौ स्मृता, विभक्तदृश्यार्थोन्मुखी पश्यन्ति भवति, ततः कथं विभागः स्यात् यतो लक्ष्यलक्षणपदयोरन्योन्यविग्रहः। स्पष्टम्? लक्ष्यलक्षणयोर्पदयोर् अन्योन्य विरहे सति, पार्थक्ये सति पश्यन्त्यां लक्ष्यलक्षणयोर्विभागस्तु भवति एव। तु यत् भवता अविभागात् अविभागः इति उक्तं तत् समीचीनं नास्ति, तस्मिन् विसङ्गतं, तत्तु विसङ्गतम्। यानि पश्यति हि स्वाक्या रूपदिक्कालभागशः तथा यदि पश्यन्ति मिथ्या पश्यन्त्युदारता यथा रूपेण पश्यन्ति निर्विभागः कथं भवेत् भविष्यन्तं वर्तमानं कथं पश्यन्त्यनागतम्। अविभागः इति पदम् अत्र मीमांस्यते खण्ड्यते। अन्यदिग्देशगेन अन्यत् दिग्देशे सत्यदर्शनं तत् अथ साधारणं ज्ञानं तादृक् किञ्चन पश्यति तथापि तद्विभेदेन भेदता तदभेदतः न किञ्चन क्रमः। क्रमः नाम वाच्यवाचकयोर्देश देश वाच्यवाचकानां देशकालानुसारी यः विभागः भवति। कुत्र पठ्यते इदानीम्? इदानीम् अस्माभिः 49तमः पठ्यते। तथापि तद्विभेदेन भेदता तदभेदतः न किञ्चन गृहीतं स्यात् तथान्या सङ्गतक्रमः। यद् भवता यत् प्रोक्तम् अविभागात् पश्यन्ति, यदि पश्यन्ति अविभागः भवन्मते तर्हि किमपि ग्रहणं न स्यात्, किञ्चन गृहीतं न स्यात्। अनेन युक्तिः दीयते। बहु प्रौढिः नास्ति किन्तु तथापि एषां मते पश्यन्ति अविभागः नास्ति, यतोहि लक्ष्यलक्षणादिभेदः ग्राहकादिभेदः तत्र वर्तते। संहृतः क्रमः इत्यस्यां संहृता जायते परः यथा क्रमः संहृतो वा किमात्मा किमात्मन्यपरत्र वा। अविभागात् पश्यन्ति सर्वतः समृद्धक्रमः इत्यस्य खण्डनं क्रियते। संहृतक्रमः अस्य विग्रहः संहृतक्रमो यस्याम् एवं विग्रहे सति इत्यस्यां संहृता जायते परः कश्चित् अन्यः संहृता पश्यन्ति व्यतिरिक्तः संहृता भवितव्यः। आगतः कि राम सलाई जी? राम सलाई महोदय। भर्तृहरिणा यद् प्रोक्तम् अविभागात् पश्यन्ति सर्वतः संगतक्रमाः तत्र सिद्धसोमानन्देन तत् असत्क्रियते। येषां मते इदानीं संगतक्रमे तत्तु जातम् अविभक्ता नाम यदि विभागः नास्ति, अविभक्ता यदि विभागः नास्ति तर्हि ग्रहणं न सिद्ध्यति। द्वितीयवस्तु सम्बन्धः अतीव अनिवार्यं भवति। तेन। न किञ्चन गृहीतं स्यात् तथान्या सङ्गतक्रम। इदानीं सङ्गतक्रम इति पदं खण्ड्यते। सङ्गतः क्रम इत्यस्यां सङ्गतता जायते पर सङ्गतक्रमः इत्यस्मिन् ये समस्तं पदः सप्तम्यर्थे पश्यन्ति किं भवति? सङ्गतक्रमः अस्य यदि एवम् अविभागः सर्वतः सङ्गतक्रमः अस्मिन् लक्षणे सङ्गतक्रमः यदि सङ्गतः क्रमो यस्याम् एवं विग्रहः कृते सति अस्य क्रमस्य सङ्गतता अपरः भवति, तेन द्वैतापत्तिः भवति। यदि सङ्गतो यया ईदृशी व्युत्पत्तिर्भवति अथवा तृतीयार्थे क्रमः सङ्गतः पश्यन्त्या सा तथा एवं चाधिकारणापेक्षया च अधिकरणापेक्षायां किम् आत्मनि सङ्गतः अपरत्र सङ्गतः इति विकल्पः जायते। तथात्मनि क्रमस्य सङ्गरणे सति तत्र तु स्वामिपदः तत्र तु ध्वनिसंसर्गराहित्यमेव विवक्षितं, यतः अव्यक्तायाः निरवयवाः वाचः यत् क्रमिकत्वं प्रतीयते तत् अव्यक्तध्वनिसंसर्गात्, अतः ध्वनिसंसर्गराहित्यमेव तत्र प्रतिपादितम्। एतेषां किं तात्पर्यं? ते एते अन्यथा सङ्गृतक्रमत्वं क्रमस्य सङ्गृतः निवारितः, अनेन अर्थः सिद्धसोमानन्देन सङ्हरणे योजने सति तस्य सङ्गृतः निवारितः न तु द्वैतापत्तेः। तत्क्रमाक्रमरूपद्वित्वप्रसङ्गः अविभागः कथं सा स्यात् यतः पश्यन्त्यसौ स्मृता। एषां मते यदि अविभागः तर्हि पश्यन्ती नास्ति, पश्यन्ती ग्रहणं न भविष्यति अविभक्तायाः, स्वयं स्वात्मानं स्वसंवेद्यात्मकत्वे स्वप्रकाशात्मकत्वम् एव तावद् भविष्यति, पदार्थानां ग्रहणं न भविष्यति। और इत्यत्र पश्यन्तीत्वात् एव दर्शनक्रियाकरणापेक्षया निर्विभागत्वं दूषितं समर्थ्यमानं परेण अशक्यं, किन्तु अनेन एकैकं पदशः खण्डनं कृतं, तद् न भवितव्यम्। जी स्वामी। सम्पूर्णं प्रकरणं मुख्यतस्तु पश्यन्ती दशायाम् अस्माकं परत्वं नास्ति, सदाशिवसम्बन्धाः अपि सत्यं। अन्येषु तन्त्रेषु पश्यन्ती दशा ईश्वरसम्बन्धिनी भवति, इच्छाशक्तिसम्पर्कात् ईश्वरदशासम्बन्धी पश्यन्ती भवति, और ज्ञानसम्बन्धात् सदाशिवसम्बन्धिनी परावाक् भवति। सा परावाक् ईश्वरेण अविनाभूता शक्त्यात्मिका सा अस्माकम् अभीष्टा। तस्याः अग्रिमे आह्निके निरूप्यमाणायाः संस्थापनाय पश्यन्ती वाक् अनेन पश्यन्त्याः परमत्वं मत्वा पाठ्यते, पश्यन्ती एव परमं नास्ति एव अस्य अभिप्रायः, खण्डनमण्डनस्य अभिप्रायः पश्यन्त्याः परमत्वम् अन्यतमत्वं नास्ति, पश्यन्त्याः परतरा परावाक् भवति, तस्मिन् अस्माभिः परमत्वं विमृश्यते। आत्मानमात्मना हन्ति देवदत्तो यथा तथा भविष्यति अत्र तत्रास्य स्वाङ्गैरैव विभागिता। उदाहरणादिभिः अविभक्ता इति पदम् अत्र विसङ्गतम् अस्ति। आत्मानमात्मना हन्ति देवदत्तो यथा तथा, यदि अविभक्ता तर्हि अस्य कर्म इति न सिद्ध्यति। हस्तादे कर्णत्वं हि मस्तकादेश्च कर्मता कर्ता मनः स्वावयवी नामृताया इदं पुनः पश्यन्त्यदृष्टमात्मानं दृष्टं वा दृष्टता कथं पश्यन्त्या दर्शनं दृष्टे न च वा हि अपबुध्यते। पश्यन्ति अदृष्टम् आत्मानं दृष्टं वा दृष्टता कथं पश्यन्त्याः दर्शनं दृष्टे न च वा उपपद्यते। पश्यन्त्याः कश्चित् अदृष्ट एव हि दर्शनं युक्तम्, अदृष्टत्वं च पश्यन्त्याः अदृष्टत्वं पश्यन्त्याः क्रियाप्रवृत्तियुक्ता न च पश्यन्त्या आत्मा प्रतिक्षणं मन्यो येन प्रतिक्षणेन दर्शनक्रियाया उपयोगे वर्तमानता स्यात् नापि तस्य आत्मनो दिक्कालावच्छेदः। सा चात्मानं प्रकाशरूपत्वात् पश्यन्त्यात्मकत्वात् किं पश्यन्तं पश्यति उत अप्रकाशरूपं जडं वा पश्यति, तस्मिन् जडे तस्मिन् सापि जडा स्यात्। अथात्मका अथा आत्माप्यस्याः प्रकाशात्मत्वात् पश्यति न च भिन्नं पश्यति अपि तु आत्मानमेव पश्यति ततस्तस्यापि पूर्वविकल्पयोगाद् अनवस्थानस्य दर्शनविश्रान्तेरभावात्। अस्मिन् ये अविभागात् पश्यन्ति इत्यत्र उदाहरणादिभिः पश्यन्ति सङ्गतक्रम इत्यत्र अनेन अनवस्थादूषणम् आशङ्कितं सिद्धसोमानन्देन। स्फोट एव हि पश्यन्ति तदन्या वा द्वयं भवेत्। इदानीं पश्यन्ति स्फोटात्मिका इति वाक्यपदी वर्तते। स्फोट एव हि पश्यन्ति तदन्या वा द्वयं भवेत् तदन्यत्वे तदैके वा तदङ्गुल्यग्ररूपता। वाक्यगत्यात्र सत्यत्वं लभ्यते न विशेषता आप्तानाप्तविचारो वा सर्वथैव निवर्तते। ये स्फोट द्वितीयं पश्यन्ति आदौ संगतक्रमा इत्यपि प्रत्याचष्टम्। इदानीं पश्यन्त्याः स्फोटरूपत्वं निवार्यते। स्फोट एव हि पश्यन्ति तदन्या वा द्वयं भवेत्। भवद्भिः स्फोटः पश्यन्ति च नित्यत्वेन अभ्युपगतौ ततः स्फोट एव वा पश्यन्ति स्यात् शब्दमात्रभेदात् ततो अन्यो वा अन्यः तत्र द्वैतं स्यात्। स्फोट एव हि पश्यन्ति एवकारेण पश्यन्ति एव स्फोटः, स्फोट एव हि पश्यन्ति यद्वा पश्यन्ति स्फोटात्मिका स्फोटः पश्यन्त्याः भिन्नम् इति वा एवं किं प्रतिपादितम् इति स्पष्टं नास्ति आशङ्क्यते। तदन्यत्वे यदि पश्यन्ति स्फोटयोर्भेदः तदन्यत्वे तदन्या वा द्वयं भवेत् द्वैतापत्तिर्भवति और तदैक्ये वा तदङ्गुल्यग्ररूपता। अङ्गुल्यग्ररूपता भवति अङ्गुल्यग्रे करिशतयूथं किं किं वर्तते अङ्गुल्यग्रे एकशतकरियूथं वर्तते। अति हस्तियूथशतमास्ते इत्यनया वाक्यस्फोटप्रतीत्या अत्र लोके न पश्यन्ति संज्ञा सत्यदर्शनरूपत्वेन सर्वस्य स्फोटस्य सत्याभिमतात् वाक्यात् विशिष्यमाणता लभ्यते। अन्यत्वपक्षे तु स्फोटस्य सति असत्यस्यापि असत्यार्थत्वं न दोषः। पश्यन्त्यात्मनस्तु शुद्धसंविद्रूपस्य मिथ्यात्वं दोष एव पश्यन्त्यैक्येन स्फोटसत्यार्थत्वात्। आप्तप्रणीतानाम् अनाप्तप्रणीतत्वविचारो वा सर्वथा तदा निवर्तते सर्वेषाम् अविशेषेण सम्यग्रूपत्वात्। आप्तप्रणीतानाम् अनाप्तप्रणीतत्वविचारो वा सर्वदा तदा निवर्तते सर्वेषाम् आगमविशेषेण सम्यग्रूपत्वात्। स्फोटसत्यार्थं पश्यन्तात्मनस्तु शुद्धसंविद्रूपस्य मिथ्यात्वं दोष एव पश्यन्त्येकेन स्फोटसत्यार्थत्वात्। स्फोटस्य सत्यत्वं तर्ह्येव भवति यदि पश्यन्त्या ऐक्यं भवति। पूर्वोक्त पश्यन्ति बहुत्ववत् नित्यस्फोटबहुत्वं ततश्च अद्वयहानि इत्येतदप्यत्र सूचितं। पश्यन्ति बहुत्ववत् नित्यस्फोटबहुत्वं। ये स्फोट नित्यस्फोटः अत्र किम् अखण्ड पदवाक्यस्फोटः वा? स्फोटस्य च कूटस्थनित्यस्य सत्यस्य वर्णपदध्वनिभिर् उपलुप्तैः अकिञ्चित् स्वरूपैर् अशक्तैर् अत्यन्तविजातीयैः कथं व्यङ्ग्यता सत्यप्रकाशनसामर्थ्यं तेषां सत्यापत्तेः। तादृग् व्यञ्जनसापेक्षा सा न किञ्चन जायते पश्यन्ती वा प्रमाणेन केनासौ प्रतिपाद्यते प्रत्यक्षगोचरत्वाद् अनुमानं प्रदूषितं भवद्भिरेव नाप्तस्य अननुभूतार्थवक्तृता। प्रमाणेन केन प्रमाणेन पश्यन्ति भवद्भिः व्यवस्थाप्यते प्रत्यक्षं तु तावत् चक्षुरादिमनोगोचरातिक्रमात् नास्ति। प्रत्यक्षरीत्या पश्यन्ति न सिद्ध्यति अवस्थे इत्यादिना भवद्भिरेव तस्य दूषणाच्च अनुमानं न सम्यगवबोधकम्। आप्तस्यापि न अननुभूतार्थवक्तृता तदपि न प्रमाणम्। आप्तेन यदि कश्चित् आप्तः पश्यन्ति भवति एवं विधा भवति स्फोटेन ऐक्यं प्राप्ता पश्यन्ति इति कश्चित् आप्तः स्थापयेत् चेत् तस्यापि अननुभूतार्थवक्तृता तेन एवं नानुभूतम्। अतैव प्रमाणं प्रत्यक्ष अनुमान और आगमेन पश्यन्त्याः पश्यन्ती न सिद्ध्यति, तदपि न प्रमाणं। तर्हि किं प्रमाणं? स्वानुभवेनैव पश्यन्तीं पश्य युक्तितः, एवं तर्हि अपरस्यासौ पश्यन्ती कर्मतां गता, यो हि पश्यति पश्यन्तीं सदेवः परमो मदः। इदानीम् एकं स्वानुभूतिप्रमाणम् अत्र यदि भवन्तो मामाहुः, इदानीं ये वैयाकरणः कथयति, वैयाकरणेन स्वमतं स्थाप्यते, स्वानुभवेनैव पश्यन्तीं पश्य युक्तितः, प्रत्यक्षं वरं न स्यात्, अनुमानं वरं न स्यात्, आप्तवाक्यम् अपि अननुभूतत्वात् अननुभूतवाक्यत्वात् आप्तम् अपि निराचष्टं, किन्तु स्वानुभवे नैव पश्यन्तीं युक्तितः पश्य, एवं तर्हि अपरस्यासौ पश्यन्ति कर्मतां गतः, यो हि पश्यति पश्यन्तीं सदेवः परमो मदः। ये स्वानुगतानुभवेन प्रमाणेन पश्यन्तीं युक्ततो योगात् समाधेरवधानात् पश्य, समाधेरवधानात् योगिभिः पश्यन्ति दशा नादश्रवणादिविधौ नादानुसन्धानेन अन्तर्मुख वृत्त्या पश्यन्ति दशा योगिभिरनुभूयते। कथम् अनुभूयते? पश्यन्ति ईषद् बहिर्मुखा, ईषद् बहिर्मुखा प्रलय सुषुप्ति साक्षिणी दशा योगिनः समाधि दशायां प्रत्यक्षं कुर्वन्ति, तो तेषां प्रत्यक्षमेव प्रमाणीक्रियतां योगात् समाधेरवधानात् पश्य, एवं तर्हि अपरस्य स्वानुभवसंज्ञकस्य प्रमाणस्य पश्यन्ति कर्मत्वं प्राप्तः, ततश्च सा परमार्थत्वेन उपगता न स्यात्। इदानीं ये शैवः ये कथयति वृत्तिकारः यत् एवं सति अपि स पश्यन्ति यत्र तु दर्शनक्रियायाः कर्मत्वेन सिद्ध्यति, तर्हि अपि ततश्च सा परमार्थत्वेन उपगता न स्यात्। परमार्थत्वेन प्रत्यक्षम् अपि नास्ति, अनुमितम् अनुमानमपि नास्ति, आप्तम् अपि आप्तवाक्येन अपि न ज्ञायते शोभनं, तर्हि किं किं भवति, स्वानुभूत्येकप्रमाणं स्यात्। यदा अस्मदादिभिः यत्र शब्दः बोधः प्रमाणं न भवति, तत्र स्वानुभूतिः प्रमाणं मन्यते, तो एवं स्वानुभूत्या क्रियतां, तच्च वृत्तिकारः उत्पलदेवाचार्यः तं च असत्करोति। योगि प्रत्यक्षं योगिभिः अवधानतया यत् प्रत्यक्षं क्रियते तत्र तु पश्यन्ति स्वयं दृश्यं दृश्याकारता जाता, सा पश्यन्ती एव न भविष्यति। अतएव प्रतिभा कथिता या वा सानुमानं न तच्यते, न चापि प्रतिपाद्यस्य कदाचित् प्रतीक्षणम्। अत्र कस्य मतम् इति अवधानतया विचारणीयं भवति यदानीं पठ्यते मूलम्। अब इदानीं केचित् इति वदन्ति, इदानीं वैयाकरण शाब्दिकेन केनापि प्रमाणेन पश्यन्ति न भवति इति स्थापितं, न अनेन शैवेन केनापि प्रमाणेन पश्यन्ति न सिद्ध्यति। प्रातिभं ज्ञानं यदा योगिनां भवति, योगि प्रत्यक्षं भवति ध्यानादिदशायां, तथा स्वानुभूतिप्रमाणं क्रियतां, तदानीं तु भवति एव। प्रतिभा कथिता या वा सानुमानं न तच्यते, न चापि प्रतिपाद्यस्य कदाचित् प्रतीक्षणं। कदाचित् प्रतीक्षणं नाम अस्य क्वचित् भवति, कदाचित् भासते कदाचित् न भासते इति प्रतिभा योगिनां प्रातिभं ज्ञानं भवति। पातञ्जलियोगसूत्रेषु अस्ति च नागतं ज्ञानम् अस्मदादिरपि क्वचित् प्रमाणं प्रातिभं यो मे भ्राता गन्ते, ह्यः मे भ्राता गन्ते इति दृश्यते, नानर्थजं न सन्दिग्धं न बाध विदुरीकृतम्। येषां मते यत् प्रातिभं ज्ञानं भवति तत् प्रातिभं ज्ञानं योगिनां समाधिदशायां यत् योगिभिः उपलभ्यते तादृशं नास्ति। श्वः मे भ्राता गन्ता इति तत्र भ्रमादि किञ्चित् नार्थजं न अनर्थजं ज्ञानं न भवति, सन्दिग्धं न भवति, बाधविधुरीकृतम् अपि न भवति। ईदृशं प्रातिभं ज्ञानम् अनेन परिभाषितं। तादृशं प्रातिभं ज्ञानं भवति यद् भवता स्वानुभूत्यैकगम्यः पश्यन्ति दशा इति प्रोक्तं, तच्च क्षोदक्षमः। प्रतिभा न चापि प्रतिपाद्यस्य कदाचित् प्रतीक्षणम्। प्रतिपाद्यं यत् प्रतिपाद्यं भवति तस्य प्रतिपाद्य कदाचित् भवति कदाचित् न भवति इति न वक्तव्यम्। इति प्रतिपाद्यं तत् तस्य सातत्यम् अपेक्षते, सर्वदा तत् उपलब्धं स्यात्। अग्रे वक्तव्यम् एव तस्यापि पश्यन्तीं पश्यया स्वयं तदानीं प्रतिपाद्यस्य किमायातं सवीक्षणात् वक्तव्यम् एव तस्यापि पश्यन्तीं स्वात्मनात्मानमथ चेत् पश्यन्ती सा भविष्यति। तदानीं अयं भावः यथा हि पर्वतादौ धूमदर्शनात् धूम अव्यभिचाराद् अग्न्यर्थान्तर्निश्चयः ह्रदादौ व्यभिचारदर्शनात् नार्थावगमः तथा विलक्षणया आत्मस्थित्या पश्यन्ती अर्थसाध्या पश्यन्ती ननु नास्माभिः कदाचित् केन अनुभवेन प्रतिपाद्या पश्यन्ति अभ्युपगता येन कदाचित् कत्वात् पश्यन्त्या विच्छिन्नदर्शनेन नित्यत्वादि दोषप्रसङ्गः। इदानीं तस्य दूषणं वादिना वैयाकरणेन अस्य समाधानं क्रियते। अस्माभिः किञ्चित् कत्वम् अत्र किञ्चित् कादाचित् कत्वम् अत्र न आशङ्कितव्यं, यतोहि अत्र अस्माभिः विच्छिन्नदर्शने अनित्यत्वात् दोषः आपद्यते, किन्तु अत्र अस्माकं मते अनित्यत्वदोषं दोषः नास्ति। स्वात्मना प्रकाशमानेन अनुभवितृत्वेन अनुभवविषयम् एव प्रकाशमानं पश्यति एवं च सततं प्रकाशमानता एव इत्यादि ता एव इत्यपि निराकरोति। यतनेन वैयाकरणेन यत् प्रोक्तं यत् अस्माभिः अस्मिन् कदाचित् कम् अस्माभिः यत् यो हि पश्यति देवः स प्रतिभा कथिता याव सानुमानं न तच्यते पश्यया स्वयम् आत्मानमेव जानाति तथाप्यस्यास्ति कर्मता असत्यः प्रतिपाद्योऽस्मिन् असत्यः प्रतिपादकः। ये आत्मानमेव जानाति तथाप्यस्यास्ति, यदि स्वसंवेदात्मकतया यदि पश्यन्ति दशां जानाति स्वयं स्वात्मानं जानाति। यथा कि उपनिषद्वाक्यं वर्तते, उपनिषद् नहि ब्राह्मणेषु वर्तते, ताण्ड्यमहाब्राह्मणे वाग्हैव पश्यन्ति वदति, वाग्हैव पश्यन्ति वदति। अत्र दृशिक्रियायाः और वचनस्य एकताम् अपेक्षते। वाग्हैव पश्यन्ति वदति, वाग् पश्यन्ति नाम वदति इत्यस्य वाचकस्य सङ्केतः और पश्यन्ति इत्यस्य वाच्यस्य सङ्केतः। तो वाच्यवाचकयोः अभेदात्मिका पश्यन्ति वेदोक्तम् अपि वर्तते, वेदेपि सम्मितम्। किन्तु अनेन आप्तवाक्यमपि पूर्वमेव प्रत्याचष्टं, वाक्यम् असत्कृतम्। सत्यत्वं सत्यत्वम् असत्यत्वेन किञ्चन साधुशब्दसमुच्चारात् कस्य स्वर्गादियोगिता पश्यन्त्याश्चेदविद्यात्वं तद्भोगौनमुख्ययोगतः मध्यमादिर्जडाया किं भोगेन शबलात्मना तस्माद् साधु साधु स्यात् शब्द विद्याफलप्रदः एवं व्याकरणस्यापि समुच्छेद उपैति ते। इदानीं वैयाकरणानां यद्यत् प्रसिद्धं वर्तते, एकः शब्दः शास्त्रपूर्वं प्रयुक्तः सर्वे लोके भवति, तदेकैकं कृत्वा अनेन उत्पलदेवाचार्येण असत्कृतं। वैयाकरणतां त्यक्त्वा विज्ञानान्वेषणेन किं भवतामप्रस्तुतेन न केवलम् इहोदितं। वैयाकरणत्वं नाम वैयाकरणत्वम् अत्र किञ्चित् विशिष्टं वर्तते। एवं व्याकरणस्यापि समुच्छेदः उपैति। अनेन वादिना वैयाकरणस्यापि विज्ञानान् अन्वेषणेन अप्रस्तुतेन प्रस्ताव अनर्हणेन ननु साधु शब्दानुशासनत्वमेव प्रधानं प्रयोजनं व्याकरणस्य व्यवस्थापितं प्रसङ्गागतं विज्ञानाभासं व्यवस्थापितम् इति काहनिः इति समर्थयति न केवलम् इत्यादिना समीक्षायाम् इति अनेन तेषामत्र सिद्धान्तप्रतीतिरस्ति इति ध्वनितम्। यतो अत्र साधुभिर्भाषितव्यं न साधु, साधुभिर्भाषितव्यं न साधुभिः, अत्र साधुभिर्भाषितं शब्दैः इति वाक्यशेषः भविष्यति। इति ब्राह्मणेन वै नैव म्लेच्छित वै ब्राह्मेच्छो हवा एष यदपशब्दः। तथा च आहिताग्निः अपरशब्दं प्रयुज्य प्रायश्चित्तीयां सारस्वतीं इष्टिं निरूपयेत इति च तथा अलम् अन्येन प्रयोजनेन सकलपुरुषार्थसाधनोपदेशनिधेर्वेदस्य व्याकरणम् अर्थबोधकत्वात् प्रधानमङ्गम् इति तस्मात् न केवलं चैव पश्यन्त्याविधानेन सम्यक् ज्ञानाभास एव उक्तो यावत् शब्दधातुसमीक्षायामपि विद्वत् भर्तृहरिणा दिक्कालादनवच्छिन्नानन्तचिन्नमात्रमूर्तये स्वानुभूत्यैकमानाय नमः शान्ताय तेजसे। तो अनेन वैयाकरणोच्छेदे व्याकरणमतम् एव व्याकरणस्यैव तावत् उच्छेदः स्यात्। व्याकरणस्य उच्छेदं न कस्यापि अभीष्टम्। एवं कृत्वा विज्ञानाभासनं तावत् समीक्षायाम् उदाहृतं स्वानुभूतिर्वर्तमानकालेनास्य भाव्यते एवं कालानवच्छेद कथमस्योदितो हितै अनन्तस्यानुभूति का परिच्छेदं विनात्मना। नमश्चिन्मात्रमूर्ते इति नमस्कारमङ्गलाचरणम् अपि एकैकं कृत्वा पदशः खण्डितम् उत्पलाचार्येण। अनन्ते अवगमः कुत्र तेजसस्त्वे शान्तता कथम् असर्वगप्रमाणं हि मूर्तिर्नोद्लक्ष्यते चितः। अत्रैव शब्दनित्यत्ववादिनो रूढतां गता। अनादिनाथ तदै अनादिनिधनं ब्रह्म शब्द ब्रह्मतत्त्वमिदक्षरम् इत्यस्य खण्डनं क्रियते। अनादिनाथ तेनैव शब्दतत्त्वेन तुल्यता आप्तानाप्तभाषित्वे विशेषो नास्ति शब्दः। नित्यत्वे शब्दतत्त्वस्य व्यङ्ग्यत्वं ध्वनिभिर्न च। यदि नित्यत्वं ध्वनिभिर्व्यङ्ग्यत्वं न भविष्यति, यदि व्यङ्ग्यत्वं तर्हि नित्यत्वं न भविष्यति। व्योमवत् चेत् न तुल्यत्वं तदा व्योम्नि अनुमेयता भवतपक्षे न किं न्याय एषा याति चेत् शिवे। तथा स्वरूपानुरूपत्वात् प्रसूतेः शिवरूपतः सत्यत्वाच्च तुल्यत्वम् अतो अस्मात् प्रविरम्यतां तुल्यत्वं शब्दाद्वैतपक्षेण शिवाद्वयस्य एतद्दूषणापादनात्। एवं ये दूषणं यत् अस्माकं मतं ब्रह्मतत्त्वं यदक्षरं यत् भवता दूष्यते तत् भवतां मतेपि तादृशं दूषणम् आयाति इति वादी कथयति। तो ननु कथं भवद्दोषारोपणेन किं पश्यन्ति इति कथ्यताम् इति नहि सर्वत्र यौगिको अर्थः सम्भवति। सन्ति हि डित्थादयो अपि शब्दाः। डित्थादयः शब्दाः ये बालक्रीडनकं डित्थः यद् बालानां क्रीडनार्थं भवति कश्चित् डित्थः। ततश्च रूढिमहिमेव कुशलादि डित्थः काष्ठमयो अस्ति, काष्ठं भवति, काष्ठमयः अस्ति इति, काष्ठमयः अस्ति डित्थः भवति। तत्रापि हस्तित्वम् इति पदं रूढिः भवति, औपचारिकं भवति। ततश्च रूढिमहिम्नेव कुशलादि इव अत्रापि पश्यन्ति निर्देशः। न च वक्तव्यं किमनेन तथापि पश्यन्ति, अथ नाम्नैव पश्यन्ति स्फुटमेव जडा ततः ज्ञानशक्तिस्मृता भङ्ग्या स्त्रीलिङ्गव्यपदेशतः। शब्दस्य विषयाख्यस्य मिश्रत्वेन इन्द्रियस्य तु सर्वदर्शनविज्ञानशून्यता पदवेदिनां। यस्माद् अनादिनिधनं शब्दतत्त्वं पराहि वाक् पश्यन्त्या वर्णमानस्ते हस्ते ग्राही कतापते। पश्यन्ती हि क्रिया तस्य यत् वैयाकरणेन ये किं मञ्जूषाकारेण ये किं भवति शब्देन्दुशेखरकारेण नागेशभट्टेन चत्वारि वाक्ये स्वीकृता। ये कैयटम् और भर्तृहरि मतम् अत्र दूष्यते। येषां मते पश्यन्ति नाम परमता, सा पश्यन्ति परामता इति पदम् एतावता खण्डितम् अनेन। पश्यन्ति न खण्डिता परामता। अथ नाम्नैव पश्यन्ति स्फुटमेव जडा ततः ज्ञानशक्तिः स्मृता भङ्ग्या स्त्रीलिङ्गव्यपदेशतः। शब्दस्य विषयाख्यस्य मिश्रत्वेन इन्द्रियस्य तु सर्वदर्शनविज्ञानशून्यता पदवेदनां। यस्मात् अनादिनिधनं शब्दतत्त्वं परा हि वाक् पश्यन्त्या वर्णमानत्वे हस्ते ग्राही कथापतेत्। पश्यन्ती हि क्रिया तस्या ये परावाक् इति नामधेयाः सा परावाक् एव यत् वैयाकरणे अनादिनिधनं ब्रह्म किम् अनादिनिधनं। ब्रह्मतत्त्वं परं हि तत् सा परावाक् एव अत्र निर्दिष्टा न तु पश्यन्ती वाक्। पश्यन्त्या वर्णमानत्वे हस्ते ग्राह्यैकता पदेत्। पश्यन्ती हि क्रिया तस्या पूर्वाभागौ पूर्वा क्रिया तस्य भागौ पूर्वा परौ स्थितः हस्तग्राह्यता पतेत् कर्मेन्द्र यदि पश्यन्त्या वर्धमानत्वे वर्ण्यमानत्वे हस्ते ग्राह्यैकता पतेत्। यदि पश्यन्ति यदा पश्यन्ति इति नामधेयः कश्चित् करणत्वात् हस्तेन ग्रहीतुम् इच्छेत् पश्यन्ती हि क्रिया तस्य भागौ पूर्वापरौ स्थितौ एतद् द्रष्टव्यमित्येतद् विमर्शः पूर्वतो भवेत्। यथा कर्तुः कुलालादैर् घटः कार्यं यदीदृशम् ईदृशः विमर्शः इच्छारूपेण तद्वदत्रापि संस्थितम्। या स्थिता पूर्वतस्तस्या इच्छायाः प्रसरः कथं यावन्न सूक्ष्म उल्लासश्चितः कार्योन्मुखः स्थितः तस्यापि सामरस्ये व्यवस्थावान् स्थितः शिवः एवं भवप्रक्रियायाः अपि सूक्ष्मतरा स्थितिः स्थिता सा न पुनः सत्या वाचो वायुगमात्मनः दृश्यते इष्यते ब्रह्मरूपत्वं घटादेरपि कथ्यतां यथा सर्वपदार्थानां भगवद्शिवरूपता तद्वत् वागिन्द्रियस्यापि न पुनः सा परादृशा। कण्ठादो वदने अत्र ये पुनः परमार्थतो वागिन्द्रियरूपस्य यदि भवन्मते शिवस्यैव सर्वव्यापकत्वं सर्वात्मकत्वं मन्यते केवलं परायाः एव शिवात्मकत्वं नहि सर्वेषां वागिन्द्रिय अपि शिवरूपः स अतएव शिवत्वं तस्य मुख्यं नास्ति। वागिन्द्रियस्य शिवत्वं मुख्यं वर्तते। शिव एव वागिन्द्रियरूपेण अपि शिवः वर्तमानः एवं व्यवस्थापनीयं। कण्ठादौ वदने वायुर्व्यापारो वाग्ऋतस्य सा करणं नादरूपादि शब्दस्यास्ति शिवात्मता तस्यापि कथिता पञ्च तत्त्वदीक्षाविधौ क्वचित् न वाचयिष्यति तद्वत् तस्मात् सर्वं शिवात्मकम् इति। एतावता वाचः इन्द्रियरूपता परभावस्तन्मयत्वं वा जगतः युक्तं नास्ति अतः सर्वं शिवात्मकम् एव उपपन्नम् इति शिवं यत् उक्तं सर्वं शब्देन भासते तद् न वक्तव्यं। शब्दस्तु अत्र पश्यन्ती वाक् नास्ति अपि तु चतुर्थे द्वितीये आह्निके वक्ष्यमाणाः परावाक् एव सा एव परमेश्वरा विना भावभूता सा एव वाक् जगदाद्याकारे स्थिताः। अद्वयवादः पश्यन्ती विचारानन्तरं अद्वयवादिनः प्रति इदानीं मार्गः। एतावता वैयाकरणमतं खण्डितम्। ॐ नानाछिद्रघटोदरस्थितमहादीपप्रभावासुरं ज्ञानं यस्य चक्षुरः अधिकरणद्वारा बहिस्पन्दते जानामि च तमेव भान्तमनुभाते तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः। इदं दक्षिणामूर्तये। ॐ नमो भगवते तुभ्यं वटमूलिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। अद्य बहु समयः जातः। नारायण नारायण। ओम स्वस्ति।